सप्तमः सर्गः अमात्यवर्णना ओम तस्यामात्या गुणैरासन्निक्ष्वाकोऽस्तु महात्मनः मन्त्रज्ञाश्चेङ्गितज्ञाश्च नित्यं प्रियहितेरताः अष्टौ बभूवुर्वीरस्य तस्यामात्या यशस्विनः शुचयश्चानुरक्ताश्च राजकृत्येषु नित्यशः दृष्टिर्जयन्तो विजयः सिद्धार्थो ह्यर्थसाधकः अशोको मन्त्रपालश्च सुमन्त्रश्चाष्टमो भवत् ओम ऋत्विजौ द्वावभिमतौ तस्यास्तावृषि सप्तमौ वसिष्ठो वामदेवश्च मन्त्रिणश्च तथा परे सुयज्ञोऽप्यथ जाबालिः काश्यपोऽथ गौतमः मार्कण्डेयस्तु दीर्घायुस्तथा कात्यायनो द्विजः एतैर्ब्रह्मर्षिभिर्नित्यं ऋत्विजस्तस्य पूर्वकाः विद्या विनीता ह्रीमन्तः कुशलानि यतेन्द्रियाः परस्परानुरक्ताश्च नीतिमन्तो बहुश्रुताः श्रीमन्तश्च महात्मानः शास्त्रज्ञा दृढविक्रमाः कीर्तिमन्तः प्रणिहिता यथा वचनकारिणः तेजः क्षमायशः प्राप्ता स्मितपूर्वाभिभाषिणः ॐ क्रोधात् कामार्थहेतोर्वा न ब्रूयुरनुतं वचः तेषामविदितं किञ्चित् स्वेषु नास्ति परेषु वा ॐ क्रियमाणं कृतं वापि चारेणापि चिकीर्षितं कुशलाव्यवहारेषु सौहृदेषु परीक्षिताः प्राप्तकालं यथा दण्डनं धारयेयुस्तेष्वपि कोशसङ्ग्रहणे युक्ता बलस्य च परिग्रहे ॐ अहितं चापि पुरुषं न हिंस्युरविदूषकम् लीलाश्चर्यतोत्साह राजशास्त्रमनुष्ठिता ॐ शुचीनां रक्षितारश्च नित्यं विषयवासिनां ब्रह्मक्षत्रम् अहिंसन्ते कोशं समपूरयन् ॐ तीक्ष्णदण्डाः सम्प्रेक्ष्य पुरुषस्य बलाबलम् शुचीनामेकबुद्धीनां सर्वेषां सम्प्रजानता ॐ नासीत् पुरे वा राष्ट्रे वा वृषावादी नरः क्वचित् चिन्न दुष्टस्तत्तासीत् बलदारो नरः ॐ प्रशान्तं सर्वमेवासीत् राष्ट्रं पुनररञ्चत सुवाससः सुवेशाश्च ते च सर्वेषु चिव्रतः ॐ हितार्थाश्च नरेन्द्रस्य जाग्रतो नय चक्षुषा गुरोर्गुणगृहीताश्च प्रख्याताश्च पराक्रमैः ॐ विदेशेष्वपि विज्ञाताः सर्वतो बुद्धिनिश्चयाः अभितो गुणवन्तश्च न चासन् गुणवर्जिताः ॐ सन्धिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदान्विताः मन्त्रसंवरणे शक्ताः लक्ष्माः सूक्ष्मासु बुद्धिषु ॐ नीतिशास्त्रविशेषज्ञाः सततं प्रियवादिनः ईदृशैस्तैरमात्यैश्च राजा दशरथो नगः ॐ उपपन्नो गुणोपेतैरन्वशा सद्वसुन्धरा अवेक्षमाणश्चारेण प्रजाधर्मेण रञ्जयन् ॐ प्रजानां पालनं कुर्वन्न धर्मं परिवर्जयन् विश्रुतस्त्रिषु वदान्यः सत्यसङ्गरः नाध्यगच्छद्विशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रवान्नतसामन्तः प्रतापहतकण्टकः सशास जगद्राजादिवं देवपतिर्यथा ॐ तैर्मन्त्रिभिर्मन्त्रहिते नियुक्तेर्वृतोऽनुरक्तैः कुशलैः समर्थैः सपार्थिवो दीप्तिमवापयुक्तस्तेजोमयैर्गोभिरिवोदितोऽर्कः श्रीमद् रामायणे बालकाण्डे सप्तमः सर्गः ॐ आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीराम जय राम स्वाहा श्रीरामाय नमः ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते सीतारामचन्द्र परब्रह्मणे नमः नमस्कारं समर्पयामि अथाष्टमः सर्गः सुमन्त्रवाक्यम् ॐ तस्यत्तेवं प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्थं दप्यमानस्य नासीद्वंशकरः सुतः ॐ चिन्तयानस्य तस्यैवं बुद्धिरासीन् महात्मनः सुतार्थं वाजिमेधेन निवर्तन्नयाम्यहम् ॐ सनिश्चितां मतिं कृत्वा यष्टव्यमिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरेव कृतात्मभिः ॐ ततो ब्रवीदिदं राजा सुमन्त्रं मन्त्रिसत्तमम् शीघ्रमानय मे सर्वान् गुरूंस्तान् ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत्सतान् सर्वान् समस्तान् वेदपालकाः ॐ सुयज्ञं वामदेवं च जाबालिपथकाश्यपं पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं श्लक्ष्णं वचनमब्रवीत् ॐ नमलालप्यमानस्य पुत्रार्थं नास्ति वै सुखं तदर्थं हयमेधेन यक्ष्यामि
इति मतिर्मम ॐ तदहंयष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्याम्यहं कामं बुद्धिरत्र विचार्यता ॐ ततः साध्विति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ॐ ऊचुश्च परमप्रीताः सर्वे दशरथं वचः सरयाश्चोत्तरे तीरे यज्ञभूमिर्विधीयता ॐ सम्भाराः सम्भ्रियन्तां ते तुरगश्च विमुच्यताः सर्वथा प्राप्स्यसे पुत्राभिप्रेतांश्च पार्थिव यस्य ते धार्मिकी बुद्धिरियं पुत्रार्थमागता ततस्तुष्टो भवद्राजा श्रुत्वैतद्विजभाषितम् ॐ अमात्यांश्चाब्रवीद्राजा हर्षपर्याकुलेक्षणः सम्भाराः सम्भ्रियन्तां मे गुरूणां वचनादिह ॐ समर्थाधिष्ठिताश्चाश्वस्सोपाध्यायो विमुच्यता सरय्याश्चोत्तरे तीरे यज्ञभूमिर्विधीयता शान्तयश्चापि वर्धन्तां यथा कल्पं यथा विधि शक्यः प्राप्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् कृतसत्तमे चित्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसाः निहतस्य च यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुरेष समाप्यते तथा विधानं क्रियतां समर्थाः करणेष्विह तथेजा ब्रुवन् सर्वे मन्त्रिणः प्रतिपूजिताः पार्थिवेन्द्रस्य तद्वाक्यं यथा ज्ञप्तन्निशम्यते तथा द्विजास्ते धर्मज्ञा वर्धयन्तो नृपोत्तमम् ॐ अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथा गतम् विसर्जयित्वा तान् विप्रान् सचिवानिदमब्रवीत् तद्विद्भिरुपदिष्टोऽयं यथावत्क्रतुराप्यता यावद्योऽयं च भवथ समर्थाः करणेष्विह इत्युक्त्वानुपशार्दूलः सचिवान् समुपस्थिताः विसर्जयित्वा स्वं वेश्म प्रविवेश महाद्युतिः ततः स गत्वा ताः पत्नीर्नरेन्द्रो हृदयप्रिया उवाचरीक्षां विशदयक्ष्येऽहं सुतकारणा तासां तेनातिकान्तेन वचनेन सुवर्चसा मुखपद्मान्यशोभन्तपद्मानीव हिमाद्यये श्रीमद्रामायणे तारकाण्डे अष्टमः सर्गः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीराम भूयो भूयो नमाम्यहम् श्रीराम जय राम जय जय राम स्वाहा रामाय नमः ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितम् यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीरामचन्द्रपरब्रह्मणे नमो नमः नमस्कारं समर्पयामि अथ नवमः सर्गः ॐ ऋष्यशृङ्गोपाख्यानम् ॐ एतच्छ्रुत्वा नः सूतो राजानमिदमब्रवीत् श्रूयतान्तत्पुरावृत्तं पुराणे च मया श्रुतम् ॐ ऋत्विग्भिरुपदिष्टोऽयं पुरावृत्तो मया श्रुतः कुमारो भगवान् पूर्वं कथितवान् कथा ॐ ऋषीणां सन्निधौ राजं स्तव पुत्रागमं प्रति पश्यतु पुत्रोऽस्ति विभाण्डक इति श्रुतः ॐ ऋष्यशृङ्ग इति ख्यातस्तस्य पुत्रो भविष्यति तवने नित्यसमृद्धो मुनिर्वनचरः सदा वनचरः सदा ॐ नान्यं जानाति विप्रेन्द्रो नित्यं पितृनुवर्तनात् दैवीयं ब्रह्मचर्यस्य भविष्यति महात्मनः ॐ लोकेषु प्रथितं राजन् विप्रैश्च कथितं सदा अस्यैवं वर्तमानस्य कालः समभिवर्तत ॐ अग्निं शुश्रूषमाणस्य पितरं च यशस्विनम् एतस्मिन्नेव काले तु रोमपादः प्रतापवान् ॐ अङ्गेषु प्रथितो राजा भविष्यति महाबलः तस्य व्यतिक्रमाद्राज्ञो भविष्यति सुदारुणा ॐ अनावृष्टिः सुघोरा वै सर्वभूतभयावहा अनावृष्ट्यान्तु वृत्तायां राजा दुःखसमन्वितः ब्राह्मणान् श्रुतवृद्धांश्च समानीय प्रवक्ष्यति भवन्तः श्रुतधर्माणो लोकचारित्रवेदिनः ॐ समादिशन्तु नियमं प्रायश्चित्तं यथा भवेत् इत्युक्तास्ते ततो राज्ञा सर्वे ब्राह्मणसत्तमाः ॐ वक्ष्यन्ति ते महीपालं ब्राह्मणा वेदपारगाः भाण्डकसुतं राजन् सर्वोपायैर्हानय ॐ आदाय्य च महीपालर्ष्यशृङ्गं सुसत्कृतं प्रयच्छकन्यां शान्तां वै विधिना सुसमाहितः ॐ तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते येनोपायेन वै शक्यमिहानेतुं सवीर्यवान् ॐ ततो राजा विनिश्चित्य सह मन्त्रिभिरात्मवान् पुरोहितमात्यांश्च प्रेषयिष्यति सत्कृता ॐ ते तु राज्ञोपच श्रुत्वा व्यथिता वनता
काननाः गच्छेमर्षेर्भीतानुनेष्यन्ति तन्नृपम् ॐ वक्ष्यन्ति चिन्तयित्वा ते तस्योपायांश्च तत्क्षमानेष्यामो वयं विप्रन्न च दोषो भविष्यति ॐ एवमङ्गाधिपेनैव गणकाभिर्षे स्तुतः आनीतो वर्षयद्देव शान्ता चास्मै प्रदीयते ऋष्यशृङ्गस्तु जामाता पुत्रांस्तव विधास्यति सनत्कुमार कथितमेतावद्याहृतमया अथ हृष्टो दशरथः सुमन्त्रम् प्रत्यभाषत शृङ्गस्वानीतो विस्तरेण तथोच्यता श्रीमद् रामायणे बालकाण्डे नवमः सर्गः ॐ आपदापहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामाय तन्नमः ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते श्रीरामचन्द्र परब्रह्मणे नमो नमः नमस्कारं समर्पयामि श्रीभद्रमारमण गोविन्द गोविन्द ॐ अथ दशमः सर्गः ॐ ऋष्यशृङ्गस्य अङ्गदेशानयनप्रकारः ॐ सुमन्त्रश्चोदितो राज्ञा प्रोवाचेदं वचः सदा शृङ्गस्वानीतो येनोपायेन मन्त्रिभिः ॐ तन्मे निगदितं सर्वं शृणु मे मन्त्रिभिः सह रोमपादमुवाचेदं सह मात्यः पुरोहितः ॐ उपायो निरपायो यमस्माभिरभिचिन्तितः ऋष्यशृङ्गो वनचरस्तपस्वाध्याय तत्परः ॐ अनभिज्ञः समारीणां विषयाणां सुखस्य च इन्द्रियार्थैरभिमतैर्नरचित्तप्रमाथिभिः ॐ पुरमानाय यिष्यामः क्षिप्रं चाध्यवसीयता गणिकास्तत्र गच्छन्तु रूपवत्यस्वलङ्कृताः विविधोपायैरानेष्यन्तीह सत्कृताः श्रुतानथेति राजा च प्रत्युवाच पुरोहितम् ॐ पुरोहितो मन्त्रिणश्च तथा चक्रुश्च ते तदा मुख्यास्तु तच्छ्रुत्वा वनं प्रविविशुर्महत् ॐ आश्रमस्याविदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने ऋषिपुत्रस्य धीरस्य नित्यमाश्रमवासिनः ॐ पितुः स नित्यसन्तुष्टो नातिचक्रामचाश्रमादेन जन्म प्रभृतिदृष्टपूर्वं तपस्विना ॐ स्त्री वा पुमान् वा यच्चान्यत् सर्वं नगरराष्ट्रजम् कदाचित्तं देशमाजगामयदृच्छया ॐ विभाण्डकसुतस्तत्र ताश्चाप्यश्यद्वराङ्गनाश्चाश्चिद्वरेषाः प्रमदा गायन्त्यो मधुरस्वरैः ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् किं वर्तसे ब्रह्मण्यातुमिच्छामहे वयम् ॐ एकस्त्वं विजने घोरे वने चरसि शंसनः अदृष्टरूपास्तास्तेन काम्यरूपा वने स्त्रियः ॐ हार्दात् तस्य पतिर्जाता ह्याख्यातुं पितरं स्वकम् पिता विभाण्डकोऽस्माकं तस्याहं सुत औरसः ऋष्यशृङ्ग इति ख्यातं नाम कर्म च मे भुवि इहाश्रमपदेऽस्माकं समीपे शुभदर्शनाः करिष्येवोऽत्र पूजां वै सर्वेषां विधिपूर्वकम् ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै ॐ तदाश्रमपदं द्रष्टुं जग्मुः सर्वाश्च तेन ताः आगतानान्तरः पूजां ऋषिपुत्रश्चकारः ॐ इदमर्घ्यमिदं पाद्यमिदं मूलमिदं फलम् प्रतिगृह्यतां पूजां सर्वा एव समुत्सुकाः ऋषेर्भीतास्तु शीघ्रं तागमनाय पतिं दधुः अस्माकमपि मुख्यानि फलानि इमानि वै द्विजया गृहाण प्रतिभद्रन्ते भक्षयस्व च माचिरम् ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददस्तस्मै भक्ष्यांश्च विविधान् शुभानि चास्वाद्य तेजस्वी फलानीति स्म मन्यते ॐ अनास्वादितपूर्वाणि वने नित्यनिवासिनः आपृच्छ्य च तथा विप्रं व्रतचर्यां निवेद्य च गच्छन्ति स्मापदेशात् ताभीतास्तस्य पितुस्त्रियः सुतासु सर्वासु काश्यपस्यात्मजो द्विजः अस्वस्थहृदयश्चासीत् दुःखाच्च परिवर्तते परेद्युस्तन्देशमाजगाम सवीर्यवान् भाण्डकसुतः श्रीमान् मनसा चिन्तयन् मुहुः मनोज्ञायत्र तादृष्टा वारमुख्यास्वलङ्कृता दृष्ट्वैव च तदा विप्रमायान्तं हृष्टमानसा उपसृत्य ततः सर्वास्तास्तमूचरितं वचः ॐ एह्याश्रमपदं सौम्यः ह्यस्माकमिति चाब्रुवन् चित्राण्यत्र बहूनि
स्युर्मूलानि च फलानि च तत्राप्येष विधिः श्रीमान् विशेषेण भविष्यति श्रुत्वा तु वचनं तासां सर्वासां हृदयङ्गमम् ॐ गमनाय पतिञ्चक्रे तञ्च निन्युस्तदा स्त्रियः तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ॐ ववर्ष सहसा देवो जगत्प्रह्लादयंस्तदा वर्षेणैवागतं विप्रं विषयं स्वं नराधिपः ॐ प्रत्युद्गम्य मुनिं प्रह्वशिरसा च बहिङ्गतः अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः ॐ वव्रे प्रसादं विप्रेन्द्रान्मा विप्रं मन्युराभिषे अन्तःपुरं प्रवेश्यास्मै कन्यां दत्त्वा यथाविधि ॐ शान्तां शान्तेन मनसा राजा हर्षमवापसः एवं सन्न्यसत्तत्र सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजाः शान्तया सह भार्यया श्रीभद्रापायणे बालकाण्डे दशमस्तर्गः ॐ आपदापहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामाय तन्नमः ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते श्रीसीतारामचन्द्रपरब्रह्मणे नमो नमः नमस्कारं समर्पयामि श्रीभद्रमारमण गोविन्द गोविन्द अथैकादशः सर्गः ऋष्यशृङ्गस्य अयोध्याप्रवेशः ॐ भूय एव हि राजेन्द्र शृणु मे वचनं हितम् स एव प्रवरः कथयामेवमब्रवीत् ॐ इक्ष्वाकूणाङ्कुले जातो भविष्यति सुधार्मिकः राजा दशरथो नाम श्रीमान् सत्यप्रतिश्रवः ॐ अङ्गराजेन सख्यं च तस्य राज्ञो भविष्यति कन्या चास्य महाभागा शान्ता नाम भविष्यति ॐ पुत्रस्तु सोऽङ्गराजस्य रोमपाद इति श्रुतः राजा दशरथो गमिष्यति महायशः ॐ अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् आहरे तत्त्वया ज्ञप्तः सन्तानार्थं कुलस्य च ॐ श्रुत्वा राज्ञो तद्वाक्यं मनसापि विचिन्त्य च दास्यते पुत्रवन्तं शान्ता भर्तारमात्मवान् ॐ प्रतिगृह्य च तं विप्रं स राजा विगतज्वरः आहरिष्यति तं यज्ञं प्रहृष्टेनान्तरात्मना ॐ तञ्च राजा दशरथो यष्टुकामः कृताञ्जलिः श्रेष्ठं वरयिष्यति धर्मवित् ॐ यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः लभते च समङ्गामं द्विजमुख्यात् विशाम्पतिः ॐ पुत्राश्चास्य भविष्यन्ति चत्वारोऽपि विक्रमाः प्रतिष्ठाकराः सर्वलोकेषु विश्रुताः ॐ एवं सदेव प्रवरः पूर्वं कथितवान् कथा सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः ॐ सत्त्वं पुरुषशार्दूलतमानय सुसत्कृतं स्वयमेव महाराज गत्वा सबलवाहनः ॐ सुमन्त्रस्य वचः श्रुत्वा हृष्टो दशरथो बब्रवीत् अनुमान्यवसिष्ठं च सूतवाक्यन्निशम्य च ॐ शान्तः पुरः सहामात्यः प्रययौ यत्र सद्विजः सरितश्चैव व्यतिक्रम्य शनैः शनैः ॐ अभिचक्राम तन्देशं यत्र वै मुनिपुङ्गवः आसाद्य तं द्विजश्रेष्ठं रोमपादसमीपगम् ॐ ऋषिपुत्रं ददर्शादौ दीप्यमानमिवानलम् ततो राजा यथा न्यायं पूजां चक्रे विशेषतः ॐ सखित्वात् तस्य वैराग्यः प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातं ऋषिपुत्राय धीमते ॐ सख्यं सम्बन्धं चैव तदातं सम्पूजयते तदातं सस्य पूजयत् एवं संस्कृतस्तेवं ॐ सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते ॐ मदीयन्नगरं यातु कार्यं हि महदुद्यतम् तथेति राजा संश्रुत्य गमनं तस्य धीमतः ॐ उवाच वचनं विप्रं गच्छत्वं सह भार्यया ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा सनृपेणाभ्यनुज्ञातः प्रययौ सह भार्यया आवन्योन्याञ्जलिं कृत्वा स्नेहात् संशिष्य चोरसा ॐ अनन्दतुर्दशरथो रोमपादश्च वीर्यवान् सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः ॐ
ॐ पौरेभ्यः प्रेषयामास दूतान् वै शीघ्रगामिनः क्रियतां नगरं सर्वं क्षिप्रमेव स्वलङ्कृतम् ॐ धूपितं सिक्तसंवृष्टं पतकाभिरलङ्कृतम् प्रदृष्टाः पौरास्ते श्रुत्वा राजानमागतम् ॐ तथा चक्रुश्च तत्सर्वं राज्ञा यत्प्रेषितं तदा स्वलङ्कृतं राजा नगरं प्रविवेशः ॐ शङ्खदुन्दुभिर्घोषैः पुरस्कृत्य द्विजर्षभम् ततः प्रमुदिताः सर्वे दृष्ट्वा तं नागराद्विजम् ॐ प्रवेश्यमानं सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा यथा दिविसुरेन्द्रेण सहस्राक्षेण काश्यपम् ॐ अन्तःपुरं प्रवेश्यैनं पूजां कृत्वा विधानतः कृत्यमिवात्मानं मेने तस्योपवाहनात् ॐ अन्तःपुरस्त्रियः सर्वाः शान्तान् दृष्ट्वा तदागताः सा भर्ता विशालाक्षीं प्रीत्यानन्दमुपागमन् ॐ पूज्यमाना च ताभिः सा राज्ञा चैव विशेषतः उवास तत्र सुखिता कञ्चित्कालं सहर्त्विजा श्रीमद् रामायणे बालकाण्डे 11 सर्गः ॐ आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय जय राम स्वाहा श्रीरामाय नमः ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेद्रामचरितं सर्वपापैः प्रमुच्यते श्रीभद्रमारमण गोविन्द गोविन्द श्रीरामचन्द्र परब्रह्मणे नमः नमस्कारं समर्पयामि अथ 12 सर्गः अश्वमेधसंहारः ॐ ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोभवत् ॐ ततः प्रसाद्य शिरसा तं विप्रं देववर्णिनं यज्ञार्थं वरयामास सन्तानार्थं कुलस्य च तथेति च स राजानमुवाच च सुसत्कृतः संहाराः सम्भ्रियन्तान्ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयता ततो नृपो ब्रवीद्वाक्यं सुमन्त्रं मन्त्रिसत्तमम् ॐ सुमन्त्रावाहय क्षिप्रमृत्विजो ब्रह्मवादिनः श्रीयज्ञं वामदेवं च जाबालिमथ काश्यपम् ॐ पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः ततः सुमन्त्रस्वरितं गत्वा त्वरितविक्रमः समानयत्सतान् विप्रान् समर्थान् वेदपारगान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं श्लक्ष्णं वचनमब्रवीत् मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखम् ॐ तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा ॐ ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि चाप्यहम् ततः साध्विति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् ॐ वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ऋष्यशृङ्गप्रोगाश्च प्रत्यूजुर्नृपतिं तदा संहाराः सम्भ्रियन्तां ते तुरगश्च विमुच्यताः सरैव्याश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् ॐ सर्वथा प्राप्स्यसे पुत्रांश्चतुरोऽपितविक्रमाः यस्य ते धार्मिकी बुद्धिरियं पुत्रार्थमागता ततः प्रीतो भवद्राजा श्रुत्वा तद्विजभाषितम् अमात्यांश्चाब्रवीत् राजा हर्षेणेदं शुभाक्षरम् ॐ संहाराः सम्भ्रियन्तां मे गुरूणां वचनादिह समर्थाधिष्ठितश्चाश्वसोपाध्यायो विमुच्यताम् ॐ सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयता शान्तयश्चापि वर्धन्तां यथा कल्पं यथा विधि ॐ शक्यस्कर्तुमयं यज्ञः सर्वेणापि महीक्षिता अपराधो भवेत् कष्टो यद्यस्मिन् क्रतु सत्तमे ॐ छिद्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसा विघ्नतस्य यज्ञस्य सद्यः कर्ता विनश्यति ॐ तद्यथा विधिपूर्वं मे क्रतुरेष समाप्यते तथा विधानं क्रियतां समर्थाः करणेष्विह तथेचिकततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यं यथा ज्ञप्तमकुर्वत ॐ ततो द्विजास्ते धर्मज्ञमस्तुपन् पार्थिवर्षभम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथा गतम् ॐ गतेष्वथ द्विजाग्र्येषु मन्त्रिणस्तान्नराधिपः विसर्जयित्वा स्वं वेश्म प्रविवेश महाद्युतिः श्रीमद् रामायणे बालकाण्डे 12 सर्गः ॐ आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्
ॐ श्रीराम जय जय राम स्वाहा श्रीरामायेदं नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीभद्रमारमण गोविन्द गोविन्द श्रीरामचन्द्र परब्रह्मणे नमः नमस्कारं समर्पयामि अथ त्रयोदशः सर्गः यज्ञशाला प्रवेशः ओम पुनः प्राप्ते वसन्ते तु पूर्णः संवत्सरो भवत् हयमेधेन वीर्यवान् अभिवाद्य वसिष्ठं च न्यायतः प्रतिपूज्य च ब्रवीत् प्रश्रितं वाक्यं प्रसवार्थं द्विजोत्तमम् ओम यज्ञो मे क्रियतां ब्रह्मन् यथोक्तं मुनिपुङ्गवा यथा न विघ्नः क्रियते यज्ञाङ्गेषु विधीयताम् ओम भवान् स्निग्धः सुवर्णमह्यं गुरुश्च परमो महान् वोढव्यो भवता चैव भारो यज्ञस्य चोद्यतः तथेचिकसराजानमब्रवीत् द्विजसत्तमः करिष्ये सर्वमेवैतद्भवता यत्समर्थितम् ओम ततो ब्रवीत् द्विजान् वृद्धान् यज्ञकर्मसु निष्ठितान् स्थाप्यते निष्ठितांश्चैव वृद्धान् परमधार्मिकान् ओम कर्मान्तिकान् शिल्पकरान् वर्धकीन् खनकानपि गणकान् शिल्पिनश्चैव तथैव नटनर्तकान् ओम तथा शुचीन् शास्त्रविदः पुरुषान् सुबहुश्रुतान् यज्ञकर्मसुनिहन्तां भवन्तो राजशासनात् ओम इष्टका बहुसाहस्री शीघ्रमानीयतामिति औपकार्याः क्रियन्तां च राज्ञां बहुगुणान्विताः ओम ब्राह्मणा वसथाश्चैव कर्तव्याः शतशः शुभाः भक्ष्यान्नपानैर्बहुभिः समुपेताः सुनिष्ठिताः ओम तथा पौरजनस्यापि कर्तव्या बहुविस्तराः आगतानां सुदूराच्च पार्थिवानां पृथक् पृथक् ओम वाजिवारणशालाश्च तथा शय्यागृहाणि च भटानां महदावासा वैदेशिकनिवासिनाम् ओम आवासा बहुभक्ष्या वै सर्वकामैरुपस्थिता पौरजानपदस्यापि जनस्य बहुशोभनम् ओम दातव्यमन्नं विधिवत् सकृत्य न तु लीलया सर्वे वर्णा यथा पूजां प्राप्नुवन्ति सुसत्कृताः ओम नचावज्ञा प्रयोक्तव्या कामक्रोधवशादपि यज्ञकर्मसु ये व्यग्राः पुरुषाः शिल्पिनस्तथा ओम तेषामपि विशेषेण पूजा कार्या यथाक्रमम् ये स्युः सम्पूजिताः सर्वे वसुभिर्भोजनेन च ओम यथा सर्वं सुविहितं न किञ्चित् परिहीयते तथा भवन्तः कुर्वन्तु प्रीतस्निग्धेन चेतसा ओम ततः सर्वे समागम्य वसिष्ठमिदमब्रुवन् यथोक्तं तत्करिष्यामो न किञ्चित् परिहास्यते ओम ततः सुमन्त्रमाहूय वसिष्ठो वाक्यमब्रवीत् निमन्त्रयस्व नृपतीन् पृथिव्यां ये च धार्मिकाः ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रांश्चैव सहस्रशः समानयस्व सत्कृत्य सर्वदेशेषु मानवाः ओम मिथिलाधिपतिं शूरञ्जनकं सत्यवादिनं निष्ठितं सर्वशास्त्रेषु तथा वेदेषु निष्ठितम् ओम तमानय महाभागं स्वयमेव सुसत्कृतं पूर्वसम्बन्धिनं ज्ञात्वा ततः पूर्वं ब्रवीमि ते ओम तथा काशीपतिं स्निग्धं सततं प्रियवादिनं सद्वृत्तं देवसङ्काशं स्वयमेवानयस्य सः ओम तथा केकयराजानं वृद्धं परमधार्मिकं श्वशुरं राजसिंहस्य सपुत्रं त्वमिहानय अङ्गेश्वरं महाभागं रोमपादं सुसत्कृतं वयस्यं राजसिंहस्य समानय यशस्विनम् ओम प्राचीनान् सिन्धुसौवीरान् सौराष्ट्रेयांश्च पार्थिवान् दाक्षिणात्यान् नरेन्द्रांश्च समस्तानानयस्व ओम सन्ति स्निग्धाश्च ये चान्ये राजानः पृथिवीतले तानायय यथा क्षिप्रं सानुगान् सह बान्धवान् ओम एतान् द्यूतैर्महाभागैरानयस्वनुपाज्ञया शिष्टवाक्यं तच्छ्रुत्वा सुमन्त्रस्त्वरितस्तः ओम व्यादिषत्पुरुषांस्तत्र राज्ञामानयने शुभाय स्वयमेव हि धर्मात्मा प्रययौ मुनिशासनात् ओम सुमन्त्रस्त्वरितो भूत्वा समानेतुं महीक्षितः ये च कर्मान्तिकाः सर्वे वसिष्ठाय च धीमते ओम सर्वं निवेदयन्ति स्म यज्ञे यदुपकल्पितं ततः प्रीतो द्विजश्रेष्ठस्तान् सर्वानिदमब्रवीत् ओम अवज्ञया न दातव्यं कस्यचिल्लीलयापि वा अवज्ञया कृतं मन्यात् दातारं नात्र संशयः ओम ततः कैश्चिदहोरात्रैरुपयाता महीक्षितः बहूनि रत्नान्यादाय राज्ञो दशरथस्य ओम ततो वसिष्ठः सुप्रीतो राजानमिदमब्रवीत् उपयाता नरव्याघ्रराजानस्तव शासनात् ओम मया च सत्कृताः सर्वे यथार्हं राजसत्तमाः च कृतं राजन् पुरुषैः सुसमाहितैः ओम निर्यातु च भवान् यष्टुं ज्ञागतनमन्तिका सर्वकामैः
द्रष्टुमर्हसि वै समन्ततः द्रष्टुमर्हसि राजेन्द्र मनसेव विनिर्मितम् तथा वसिष्ठवचना दृश्यशृङ्गस्य चोभयोः दिवसे शुभनक्षत्रे निर्यातो जगदीपतिः ततो वसिष्ठप्रमुखाः सर्व एव द्विजोत्तमाः ऋष्यशृङ्गम् पुरस्कृत्य यज्ञकर्मारभंस्तदा यज्ञमागताः सर्वे यथा शास्त्रम् यथा विधि ॐ श्रीमांश्च सह पत्नीभिः राजा दीक्षामुपाविशत् रामायणे बालकाण्डे त्रयोदशः सर्गः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते रमण गोविन्द गोविन्द श्रीरामचन्द्र परब्रह्मणे नमः नमस्कारं समर्पयामि अथ चतुर्दशः सर्गः अश्वमेधः ॐ अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरङ्गमे त्रयोश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत ऋष्यशृङ्गम् पुरस्कृत्य कर्मचक्रद्विजर्षभाः अश्वमेधे महायज्ञे राज्ञस्तस्य महात्मनः ॐ कर्म कुर्वन्ति विधिवद्याजका वेदपारगाः यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः ॐ प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदन् द्विजाः चतुष्टविधिवत् सर्वमधिकं कर्मशास्त्रतः पूज्य ततो हृष्टाः सर्वे चक्रुर्यथा विधि प्रातः समनपूर्वाणि कर्माणि मुनिपुङ्गवाः ऐन्द्रश्च विधिवद्दत्तो राजा चाभिष्टुतो नघः आद्यं दिनं च सवनं प्रावर्तत यथा क्रमम् ॐ तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा कर्माणि मुनिपुङ्गवाः आह्वयाञ्चक्रिरे तत्र शक्रादीन् विबुधोत्तमाः ऋष्यशृङ्गादयो मन्त्रैः शिक्षाक्षरसमन्वितैः ॐ गीतिभिर्मधुरैः स्निग्धैर्मन्त्राह्वानैर्यथार्हतः होतारो दुरावाह्यः विर्भागान् दिवौकसा न चाहुतमभूत् तत्र स्खलितं वापि किञ्चन दृश्यते ब्रह्मवत् सर्वं क्षेमयुक्तं हि चक्रिरे तेष्वः सुश्रान्तो वा क्षुधितो वापि दृश्यते विद्वान् ब्राह्मणस्तत्र नाशतानुचरस्तथा ब्राह्मणा भुञ्जते नित्यं नाथवन्तश्च भुञ्जते तापसा भुञ्जते च विश्रमणा भुञ्जते तथा ॐ वृद्धाश्च व्याधिताश्चैव स्त्रियो बालास्तथैव च अनिशं भुञ्जमानानां न तृप्तिरुपजायते दीयतामन्नं वासांसि विविधानि च इति संचोदितास्तत्र तथा चक्रुरनेकशः अन्नकूटाश्च बहवो दृश्यन्ते पर्वतोपमाः दिवसे तत्र सिद्धस्य विधिवत्तदा ॐ नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणस्तथा अन्नपानैः सुविहितास्तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः तृप्तास्म भद्रन्ते इति शुश्राव राघवः ॐ स्वरं कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन् उपासते च तानन्ये सुकृष्टमणिकुण्डलाः ॐ कर्मान्तरे तदा विप्राहेतुवादान् बहूनपि प्राहुस्मवाग्मिनो धीराः परस्पर जिगीषया दिवसे तत्र संसर्तते कुशला द्विजाः सर्वकर्माणि चक्रुस्ते यथा शास्त्रं प्रचोदिताः नाशडङ्गविदत्रासीन्नाव्रतो नाबहुश्रुतः तस्यास्तस्य वैराग्यो नावादकुशलाद्विजाः ॐ प्राप्ते यूपोच्छ्रये तस्मिन् षड्वैल्वाः खादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे ॐ श्लेष्मातकमयस्त्वेको देवदारुमयस्तथा एव विहितौ तत्र बाहुव्यस्तपरिग्रहौ ओङ्कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञको विदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृता भवन् ॐ एकविंशतियूपास्ते एकविंशत्यरत्नयः एकविंशत्यैकैकं समलङ्कृताः विन्यस्ता विधिवत् सर्वे शिल्पिभिः सुकृता दृढाः अष्टाश्रयः सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्ग
गन्धैश्च भूषिता सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः निर्ब्राह्मणैस्तत्र कुशलैः शुल्बकर्मणि सचित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैर्पक्षो वै त्रिगुणोऽष्टादशात्मकः युक्तास्तत्र पशवस्तत्तदुद्दिश्य दैवतम् उरगाः पक्षिणश्चैव यथा शास्त्रम् प्रचोदिताः शापित्रे तु हयस्तत्र तथा जलचराश्च ये सर्वमेवैतन्नियुक्तम् शास्त्रतस्तदा पशूनां त्रिशतं तत्र यूपेषु नियतं तदा रत्नोत्तमम् तस्य राज्ञो दशरथस्य च कौसल्यातं हयं तत्र परिचर्य समन्ततः मन्त्रिभिः परमया मुदा पतत्रिणा तदा सार्धं सुस्थितेन च चेतसा सत्रजनीमेकाम् कौसल्या धर्मकाम्यया होताध्वर्यस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्या च वातामपराम् तथा पतत्रिणस्तस्य वपाबुद्धृत्य नियतेन्द्रियः परमसम्पन्नः श्रवयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्णुदन् पापमात्मनः हयस्य यानि चाङ्गानि तानि सर्वाणि भूसुराः अग्नौ प्रास्यन्ति विधिवत् समस्ताः षोडशर्त्विजः प्रक्षशाखासु यज्ञानामन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भाग इष्यते त्रिजहोऽश्वमेधः सङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोमहस्तस्य प्रथमं परिकल्पितम् द्वितीयं सङ्ख्यातमतिरात्रं तथोत्तरम् कारितास्तत्र बहवो विहिताः शास्त्रदर्शनाः ज्योतिष्टोमायुषी चैव मतिरात्रौ च निर्मितौ अभिजिद्विश्वजिच्चैव वक्तोर्यामो महाक्रतुः प्राचीं होत्रे ददौ राजादिशं स्वकुलवर्धनः आध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे च तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभुविहिते पुरा क्रतुं समाप्यतु सदा न्यायतः पुरुषर्षभः ऋग्भ्यो हि ददौ राजाधरान्ताकुलवर्धनः ऋत्विजस्त्वब्रुवन् सर्वे राजानङ्गतकल्मषम् भवानेव महीं कृत्स्नामेको रक्षितुमर्हति न भूम्या कार्यमस्माकं न हि शक्ता स्म पालने तथा स्वाध्यायकरणे वयं नित्यं हि भूमिपा निष्क्रियं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतम् तत्प्रयच्छ नरश्रेष्ठधरण्या न प्रयोजनम् एवमुक्तो नरपतिर्ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दशदेभ्यो ददौ नृपः दशकोटिस्वर्णस्य रजतस्य चतुर्गुणम् ऋत्विजस्तु ततः सर्वे प्रददुः सहिता वसू ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्योचुर्मुदिताभृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसङ्ख्यं ब्राह्मणेभ्यो ददौ नृपः दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् कस्मैचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु नृपतिर्द्विजेषु द्विजवत्सलः प्रणाममकरोत्तेषां हर्षपर्याकुले क्षणः तस्याशिषोऽथ विधिवद् ब्राह्मणैः समुदाहृतः उदारस्य नृवीरस्य धर्मण्यां प्रणतस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापापहं स्वर्णयनं दुस्तरं पार्थिवर्षभैः ततो ब्रवीदृश्यशृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं त्वं तु कर्तुमर्हसि सुव्रता तथेति स राजानमुवाच द्विजसत्तमः भविष्यन्ति सुता राजंश्चत्वारस्ते कुलोद्भवाः श्रीमद् रामायणे बालकाण्डे चतुर्दशः सर्गः ॐ आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितम् रामचरितं सर्वपापैः प्रमुच्यते रमण गोविन्द गोविन्द श्रीरामचन्द्रपरब्रह्मणे नमः नमस्कारं समर्पयामि अथ पञ्चदशः सर्गः रावणवधोपायः
ॐ मेधावी तु ततो ध्यात्वा स किञ्चिदिदमुत्तरम् अन्धसंन्यस्तस्तन्तु वेदज्ञो नृपमब्रवीत् ॐ इष्टिन्तेऽहं करिष्यामि पुत्रीयां पुत्रकारणात् प्रोक्तैर्मन्त्रैः सिद्धां विधानतः ॐ ततः प्राक्रमतिष्ठिन्तां पुत्रीयां पुत्रकारणात् चाग्नौ तेजस्वी मन्त्रदृष्टेन कर्मणा ॐ ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः प्रतिग्रहार्थं वै समवेता यथा विधि ॐ ताः समेत्य यथा न्यायं तस्मिन् सदसि देवताः लोककर्तारं ब्रह्माणं वचनं महत् ॐ भगवंस्त्वत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्याच्छासितुं तन्न शक्नुमः ॐ त्वया तस्मै वरो दत्तः प्रीतेन भगवान् पुरा मानयन्तश्च तन्नित्यं सर्वं तस्य क्षमामहे ॐ उद्वेजयति लोकां स्त्रीनुच्छ्रितान् वेष्टि दुर्मतिः शक्रं त्रिदशराजानं प्रदर्शयितुमिच्छति ॐ ऋषीन् यक्षान् स गन्धर्वान् असुरान् ब्राह्मणांस्तथा अतिक्रामति दुर्धर्षो वरदानेन मोहितः ॐ नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः जलोर्विमाने तं दृष्ट्वा समुद्रोऽपि न कम्पते ॐ सुमहन्नो भयं तस्माद् राक्षसात् घोरदर्शनात् पदार्थं तस्य भगवन्नुपायं कर्तुमर्हसि ॐ एवमुक्तः सुरैः सर्वैश्चिन्तयित्वा ततो ब्रवीत् अन्तायं विदितस्तस्य वधोपायो दुरात्मनः ॐ तेन गन्धर्वयक्षाणां देवदानवरक्षसाः वागुप्ता तथेत्युक्तं च तन्मया ॐ नाकीर्तयदवज्ञानात् तद्रक्षो मानुषांस्तदा तस्मात् समानुषाद् वध्यो मृत्युर्नान्योऽस्य विद्यते ॐ एतच्छ्रुत्वा प्रियं वाक्यं ब्रह्मणा समुदाहृतम् देवा महर्षयः सर्वे प्रहृष्टास्ते भवंस्तदा ॐ एतस्मिन्नन्तरे विष्णुरुपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः ॐ ब्रह्मणा च समागम्य तत्र तस्थौ समाहितः ब्रुवन् सुराः सर्वे समभिष्टूय सन्नता ॐ त्वान्नियोक्ष्यामहे विष्णो लोकानां हितकाम्यया राज्ञो दशरथस्य त्वमयोध्याधिपतेः प्रभो ॐ धर्मज्ञस्य वदान्यस्य महर्षि समतेजसः तस्य भार्यासु तिसृषु श्रीकीर्त्युपमासु च ॐ विष्णो पुत्रत्वमागच्छ कृत्वात्मानं चतुर्विधम् तत्र त्वं मानुषो भूत्वा प्रवृद्धं लोककण्टकम् ॐ अवध्यं दैवतैर्विष्णो समरे जहि रावणम् स हि देवान् स गन्धर्वान् सिद्धांश्च मुनिसत्तमा ॐ राक्षसो रावणो मुख्यो वीर्योत्सेकेन बाधते ऋषयस्तु ततस्तेन गन्धर्वाः सरसस्तथा ॐ क्रीडन्तो नन्दनवने रौद्रेण किल हिंसिता पदार्थं वयमायातास्तस्य वै मुनिभिः सह ॐ सिद्धगन्धर्वयक्षाश्च ततस्त्वां शरणं गताः गतिः परमादेव सर्वेषां नः परन्तप ॐ वधाय देव शत्रूणां नृणां लोके मनः कुरु एवमुक्तस्तु देवेशो विष्णुस्त्रिदश पुङ्गवः ॐ पितामह पुरोगांस्तान् सर्वलोकनमस्कृतः त्रिदशान् सर्वान् समेतान् धर्मसंहितान् ॐ भयं त्यजत भद्रं मोहितार्थं युधि रावणम् पुत्रपौत्रं सामात्यं समित्रज्ञातिबान्धवम् ॐ हत्वा क्रूरं दुरात्मानं देवर्षीणां भयावहम् दशवर्षसहस्राणि दशवर्षशतानि च यस्यामि मानुषे लोके पालयन् पृथिवीमिमाम् एवं दत्त्वा वरं देवो देवानां विष्णुरात्मवान् ॐ मानुष्ये चिन्तयामास जन्मभूमिमथात्मनः साक्षः कृत्वात्मानं चतुर्विधम् ॐ पितरं रोचयामास तदा दशरथं नृपम् ततो देवर्षि गन्धर्वाः सरुद्राः साप्सरोगणाः स्तुतिभिर्दिव्यरूपाभिस्तुष्टुपुर्मधुसूदनम् तमुद्धतं रावणमुग्रतेजसं प्रवृद्धधर्मं त्रिदशेश्वरद्विषम् रावणं साधु तपस्वि कण्टकं तपस्विनामुद्धरतं भयावहम् तमेव हत्वा सबलं सबान्धवं विरावणं रावणमुग्रपौरुषम् स्वर्लोकागच्छ गतज्वरश्चिरं सुरेन्द्रगुप्तं गतदोषकल्मषम् ॐ ततो नारायणो विष्णुर्नियुक्तः सुरसत्तमैः जानन्नपि सुरावेदं श्लक्ष्णं वचनमब्रवीत् ॐ उपायः को वधे तस्य राक्षसाधिपतेः सुराः समास्थाय निहन्यामृषिकण्टकम् ॐ एवमुक्ताः सुराः सर्वे प्रत्योचुर्विष्णुमव्ययम् मानुषं रूपमास्थाय रावणं जहि संयुगे ॐ सहितेऽपे तपस्तीव्रं दीर्घकालमरिन्दमा येन तुष्टो भवद्ब्रह्मा लोकगुरुर्लोकपूर्वजः
ॐ सन्तुष्टः प्रददौ तस्मै राक्षसाय वरं प्रभुः नानाविधेभ्यो भूतेभ्यो भयं नान्यत्र मानुषा ज्ञाताः पुरा तेन वरदाने हि मानवाः एवं पितामहः तस्माद्वरं प्राप्य सगर्वितः उत्साहयति लोकां स्त्रीं स्त्रियश्चाप्यपकर्षति तस्मात् तस्य वधो दृष्टो मानुषेभ्यः परन्तप ॐ इत्येतद्वचनं श्रुत्वा सुराणां विष्णुरात्मवान् पितरं रोचयामास तदा दशरथं नृपम् ॐ स चाप्यपुत्रो नृपतिस्तस्मिन् काले महाद्युतिः अयजत्पुत्रिमायुष्यं पुत्रेप्सुररिसूदनः ॐ सकृत्वा निश्चयं विष्णुरामन्त्र्य च पितामहम् अन्तर्धानं गतो देवैः पूज्यमानो महर्षिभिः ॐ ततो वै यजमानस्य पावकादतुलप्रभम् प्रादुर्भूतं महद्भूतं महावीर्यं महाबलम् ॐ कृष्णं रक्ताम्बरधरं रक्तास्यं दुन्दुभिस्वरम् स्निग्धहर्यक्षतनुजश्मश्रुप्रवरमूर्धजम् ॐ शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गसमुच्छेदं दृप्तशार्दूलविक्रमम् ॐ दिवाकरसमाकारं दीप्तानलशिखोपमम् तप्तजाम्बूलदमयीं राजतान्तपरिच्छदाम् ॐ दिव्यपायससम्पूर्णां पात्रीं पत्नीमिव प्रियाम् विपुलान्दोर्भ्यां स्वयं मायामयीमिव ॐ समवेक्ष्याब्रवीद्वाक्यमिदं दशरथं नृपम् राजापत्यं नरं विद्धि मामिहाभ्यागतं नृपा ॐ ततः परं तदा राजा प्रत्युवाच कृताञ्जलिः भगवन् स्वागतं तेऽस्तु किमहङ्करवाणि ते ॐ अथो पुनरिदं वाक्यं प्राजापत्यो नरोऽब्रवीत् राजन्नर्चयता देवानद्यप्राप्तमिदं त्वया ॐ इदं तु नृपशार्दूलपायसं देवनिर्मितम् प्रजाकरं गृहाणत्वं धन्यमारोग्यवर्धनम् ॐ भार्याणामनुरूपाणामश्नीतेति प्रयच्छ वै तासु त्वं प्राप्स्यसे पुत्रान् यथार्थं यजसे नृपा तथेति नृपतिः प्रीतः शिरसा प्रतिगृह्यता पात्रीं देवान्नपूर्णान् देवदत्तां हिरण्मयीम् ॐ अभिवाद्य च तद्भूतमद्भुतं प्रियदर्शनम् मुदा परमया युक्तश्चकाराभिप्रदक्षिणम् ततो दशरथः प्राप्य पाकसं देवनिर्मितम् बभूव परमप्रीतः प्राप्य वित्तमिवाधनः ततस्तदद्भुतं प्रख्यं भूतं परमभास्करम् संवर्तयित्वा तत्कर्म तत्रैवान्तरधीयत ॐ हर्षरश्मिभिरुद्योतं तस्यान्तः पुरमाबभौ सोऽन्तःपुरं प्रविश्यैव कौसल्यामिदमब्रवीत् ॐ पायसं प्रतिगृह्णीष्व पुत्रीयमिदमात्मनः कौसल्यायै नरपतिः पायसार्धं ददौ तदा ॐ अर्धादर्धं ददौ चापि सुमित्रायै नराधिपः कैकेय्यै चावशिष्टार्धं ददौ पुत्रार्थकारात् ॐ प्रददौ चावशिष्टार्धं पायसस्यामृतोपमम् अनुचिन्त्य सुमित्रायै पुनरेव महीपतिः ॐ एवं तासां ददौ राजा भार्याणां पायसं पृथक् आस्त्वे तत्पायसं प्राप्य नरेन्द्रस्योत्तमा स्त्रियः सम्मानं मेदिरे सर्वाः प्रहर्षोदितचेतसः ॐ ततस्तुताः प्राश्य तदुत्तमस्त्रियो महीपतेरुत्तमपायसं पृथक् दाशनादित्यसमानतेजसोचिरेण गर्भान् प्रतिपेदिरे तदा ॐ ततस्तु राजा प्रसमीक्ष्यता स्त्रियः प्ररूढगर्भाः प्रतिलब्धमानसः बभूव हृष्टस्त्रिदिवे यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः श्रीमद् रामायणे बालकाण्डे षोडशः सर्गः ॐ आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीभद्रमारमण गोविन्द गोविन्द विष्णुर्विष्णुर्विष्णुः ॐ श्रीभद्रमारमण गोविन्द गोविन्द अथ सप्तदशः सर्गः ऋक्षवानरोत्पत्तिः ॐ पुत्रत्वं तु गते विष्णुराज्ञस्तस्य महात्मनः उवाच देवताः सर्वाः स्वयं भूर्भगवानिदम् ॐ सत्यसन्धस्य वीरस्य सर्वेषां नो हितैषिणः विष्णोः सहायान् बलिनसृजध्वं कामरूपिणः ॐ मायाविदश्च शूरांश्च वायुवेगसमाञ्जने नयज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान् ॐ संहार्यानुपायज्ञान् सिंहसंहननाद्वितान् सर्वास्त्रगुणसम्पन्नान् अमृतप्राशनानिव ॐ अप्सरस्सु च
मुख्यासु गन्धर्वीणां तनूषु च किन्नरीणां च गात्रेषु वानरीणां तनूषु च यक्षपन्नगकन्यासु ऋषिविद्याधरीषु च हरिरूपेण पुत्रान् स्तुल्यपराक्रमान् ॐ पूर्वमेव मया सृष्टो जाम्बवान् वृक्षपुङ्गवः ब्रह्ममाणस्य सहसा मम वक्त्रादजायत ते तथोक्ता भगवता तत्प्रतिश्रुत्य शासनम् जनयामासु रेवन्ते पुत्रान् वानररूपिणः ऋषयश्च महात्मानः सिद्धविद्याधरो चारणाश्च सुतान् वीरान् ससुर्वनचारिणः वानरेन्द्रं महेन्द्राभमिन्द्रो वालिनमात्मजम् सुग्रीवं जनयामास तपस्तपदाम्बरः ॐ बृहस्पतिस्वजनयतारं नाम महाहरिम् सर्ववानरमुख्यानां बुद्धिमन्तमनुत्तमम् ॐ धनदस्य सुतः श्रीमान् वानरो गन्धमादनः विश्वकर्मात्वजनेन्नलं नाम महाहरिम् ॐ पावकस्य सुतः श्रीमान् नीलोऽग्निसदृशप्रभुः तेजसा यशसा वीर्यादत्यरिच्यतवीर्यवान् ॐ रूपद्रविणसम्पन्नावश्विनौ रूपसम्मतौ मैन्दं च द्विविधं चैव जनयामास तु स्वयम् ॐ वरुणो जनयामास सुषेणं नाम वानरम् शरभं जनयामास पर्जन्यस्तु महाबलम् ॐ मारुतस्यात्मज श्रीमान् हनुमान् नाम वानरः वज्रसंहननोपेतो वैनतेय समोजवे ॐ सर्ववानरमुखेषु बुद्धिमान् बलवानपि दशग्रीववधेरता प्रमेय बलावीरा विक्रान्ताः कामरूपिणः एकजाचलसङ्काशावपुष्पन्तो महाबला ॐ वृक्षवानरवो पुच्छाः क्षिप्रमेवाभिजज्ञिरे यस्य देवस्य यद्रूपं येषो यश्च पराक्रमः ॐ अजायत समन्तेन तस्य पृथक् पृथक् गोलाङ्गूलीषु चोत्पन्नाः केचित् सम्मतविक्रमाः ॐ वृक्षीषु च तथा जाता वानराः किन्नरीषु च देवा महर्षिगन्धर्वास्तार्क्ष्या यक्षा यशस्विनः ॐ नागाः किंपुरुषाश्चैव सिद्धविद्याधरो बहवो जनयामासुरहृष्टास्तत्र सहस्रशः चारणाश्च सुतान् वीरान् ससृजुर्वनचारिणः वानरान् सुमहाकायान् सर्वान् वै वनचारिणः अप्सरस्सु च मुख्यासु तथा विद्याधरीषु च नागकन्यासु च तथा गन्धर्वीणां तनूषु च ॐ कामरूपबलोपेता यथा कामं विचारिणः सिंहशार्दूलसदृशादर्पेण च बलेन च ॐ शिलाप्रहरणाः सर्वे पादपयोधिनः नखदंष्ट्रायुधाः सर्वे सर्वास्त्रकोविदाः विचारयेजुःशैलेन्द्रान् भेदयेजुस्थिरान् द्रुमान् शोभयेयुश्च वेगेन समुद्रं सरितां पतिम् ॐ दारयेयुः क्षितीं पद्भ्यामाप्लवेयुर्महार्णवम् नभस्थलं विषेयुश्च गृह्णीयुरपितो यदा ॐ गृह्णीजुरपि मातङ्गान् मत्तान् प्रव्रजतो वने वर्धमानाश्च नादेन पातयेयुर्विहङ्गमाः ॐ ईदृशानां प्रसूतानि हरीणां कामरूपिणां शतसहस्राणि यूथपानां महात्मनाः ॐ ते प्रधानेषु यूथेषु हरीणां हरियूथपाः भूर्यूथपः श्रेष्ठा वीरांश्चाजनयन् हरीम् ॐ अन्ये रक्षपतः प्रस्थानुपतस्तुः सहस्रशः अन्ये नानाविधान् शैलान् भेजिरेकाननानि च ॐ सूर्यपुत्रं च सुग्रीवं शक्रपुत्रं च वालिनम् नातरावपदस्वसे सर्वे च हरियूथपाः ॐ नलं नीलं हनुमन्तमन्यांश हरियूथपाः वेदाक्षबलसम्पन्नाः सर्वे युद्धविशारदाः ॐ विचरन्तोर्दयन्तर्पान् सिंहव्याघ्रमहोरगांश सर्वान् महाबाहुर्वाली विपुलविक्रमः ॐ जुगोपभुजवीर्येण ऋक्षगोपुच्छवानराः धैर्यं पृथिवीशूरैः सपर्वतवनार्णवाः ॐ कीर्णाविधसंस्थानैर्नानाव्यञ्जनलक्षणैः ॐ तैर्मेघवृद्धाचलकूटकल्पैर्महाबलैर्वानरयूथपादैः बभूवभूर्भीमशरीररूपैः समावृता रामसहायहेतोः इति श्रीमद् रामायणे बालकाण्डे 17 सर्गः। ॐ आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा श्रीरामाय नमः। ॐ इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते। श्रीभद्रमारमण गोविन्द गोविन्द। ॐ श्रीरामचन्द्र परब्रह्मणे नमः। नमस्कारं समर्पयामि।